स्वस्यवादिनः सुरभिनो मुखाकर्पण आयुगुफितारिखत शंभ सदाशिवाय नमः रुद्राय नमः दधिस्नानं समर्पयामि। ओम मधुवातारितायते मधुक्षरन्ति सिन्धवः यो निरिन्द्राय त्वा जुष्टतमं शर्करास्नानान्ते शुद्धोदकस्नानम् आचमनीयं समर्पयामि। ओम नमस्ते रुद्रमन्यौतोतैखवे नमः बाहुभ्यामुतते नमः जाते रुद्रशिवा तनूरघोरा पापकाशिनी तया नतन्वा सन्तमया गिरिशन्ता विजाकसेः यामिखों गिरिशन्तास्ते बिभर्गतवे शिवाङ्गेरित्रताङ्कुरुमाय गोसेः पुरुखं जगतः शिवेन च त्वा गिरिशाच्छा वदामसि तथा नः सर्वमिज्झागदयस्मगोषमनाशत अद्योचदयुक्ता प्रथमो दैवोऽभिककाहि च सर्वाञ्जं भयं सर्वाच्च धातु धान्यो ये पराशिष्ट शान्तिर्भवतु अमृताभिषेकोऽस्तु। हर हर महादेवा। ओम पया पृथिव्यां पयोखदिगुपयो दिव्यन्तरिक्षे पयोधा आचमनीयं समर्पयामि। दधिस्नानं स्वस्यवादिनः सुरभिनो मुखाकर्पण आयुगुफितारिखत शंभ सदाशिवाय नमः रुद्राय नमः दधिस्नानं समर्पयामि। ओम मधुवातारितायते मधुक्षरन्ति सिन्धवः यो निरिन्द्राय त्वा जुष्टतमं शर्करास्नानान्ते शुद्धोदकस्नानम् आचमनीयं समर्पयामि। ओम नमस्ते रुद्रमन्यौतोतैखवे नमः बाहुभ्यामुतते नमः जाते रुद्रशिवा तनूरघोरा पापकाशिनी तया नतन्वा सन्तमया गिरिशन्ता विजाकसेः यामिखों गिरिशन्तास्ते बिभर्गतवे शिवाङ्गेरित्रताङ्कुरुमाय गोसेः पुरुखं जगतः शिवेन च त्वा गिरिशाच्छा वदामसि तथा नः सर्वमिज्झागदयस्मगोषमनाशत अद्योचदयुक्ता प्रथमो दैवोऽभिककाहि च सर्वाञ्जं भयं सर्वाच्च धातु धान्यो ये पराशिष्ट शान्तिर्भवतु अमृताभिषेकोऽस्तु। हर हर महादेवा। ओम पया पृथिव्यां पयोखदिगुपयो दिव्यन्तरिक्षे पयोधा आचमनीयं समर्पयामि। दधिस्नानं स्वस्यवादिनः లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి. మరిన్ని వీడియోల కోసం బెల్ సింబల్ పై క్లిక్ చేయండి.